అందరికీ నమస్సుమాంజలులు. స్తోత్ర కథనం ఛానల్కు స్వాగతం. శ్రీ గణపతి సహస్రనామావళి. ఓం గణేశ్వరాయ నమః. ఓం గణక్రీడాయ నమః. ఓం గణనాథాయ నమః. ఓం గణాధిపాయ నమః. ఓం ఏకదంష్ట్రాయ నమః. ఓం వక్రతుండాయ నమః. ఓం గజవక్త్రాయ నమః. ఓం మహోదరాయ నమః. ఓం లంబోదరాయ నమః. ఓం ధూమ్రవర్ణాయ నమః. ఓం వికటాయ నమః. ఓం విఘ్ననాయకాయ నమః. ఓం సుముఖాయ నమః. ఓం దుర్ముఖాయ నమః. ఓం బుద్ధాయ నమః. ఓం విఘ్నరాజాయ నమః. ఓం గజాననాయ నమః. ఓం భీమాయ నమః. ఓం ప్రమోదాయ నమః. ఓం ఆమోదాయ నమః. ఓం సురానందాయ నమః. ఓం మదోత్కటాయ నమః. ఓం హేరంబాయ నమః. ఓం శంబరాయ నమః. ఓం శంభవే నమః. ఓం లంబకర్ణాయ నమః. ఓం మహాబలాయ నమః. ఓం నందనాయ నమః. ఓం అలంపటాయ నమః. ఓం అభీరవే నమః. ఓం మేఘనాదాయ నమః. ఓం గణంజయాయ నమః. ఓం వినాయకాయ నమః. ఓం విరూపాక్షాయ నమః. ఓం ధీరసూరాయ నమః. ఓం వరప్రదాయ నమః. ఓం మహాగణపతయే నమః. ఓం బుద్ధిప్రియాయ నమః. ఓం క్షిప్రప్రసాదనాయ నమః. ఓం రుద్రప్రియాయ నమః. ఓం గణాధ్యక్షాయ నమః. ఓం ఉమాపుత్రాయ నమః. ఓం అఘనాసనాయ నమః. ఓం కుమారగురవే నమః. ఓం ఈశానపుత్రాయ నమః. ఓం మూషికవాహనాయ నమః. ఓం సిద్ధిప్రియాయ నమః. ఓం సిద్ధిపతయే నమః. ఓం సిద్ధయే నమః. ఓం సిద్ధివినాయకాయ నమః. ఓం అవిఘ్నాయ నమః. ఓం తుంబురవే నమః. ఓం సింహవాహనాయ నమః. ఓం మోహినీప్రియాయ నమః. ఓం కటం కటాయ నమః. ఓం రాజపుత్రాయ నమః. ఓం శాలకాయ నమః. ఓం సంమితాయ నమః. ఓం అమితాయ నమః. ఓం కూష్మాండసామసంభూతయే నమః. ఓం దుర్జయాయ నమః. ఓం ధూర్జయాయ నమః. ఓం జయాయ నమః. ఓం భూపతయే నమః. ఓం భువనపతయే నమః. ఓం భూతానాం పతయే నమః. ఓం అవ్యయాయ నమః. ఓం విశ్వకర్త్రే నమః. ఓం విశ్వముఖాయ నమః. ఓం విశ్వరూపాయ నమః. ఓం నిధయే నమః. ఓం ఘృణయే నమః. ఓం కవయే నమః. ఓం కవీనాం వృషభాయ నమః. ఓం బ్రహ్మణ్యాయ నమః. ఓం బ్రహ్మణస్పతయే నమః. ఓం జ్యేష్ఠరాజాయ నమః. ఓం నిధిపతయే నమః. ఓం నిధిప్రియపతిప్రియాయ నమః. ఓం హిరణ్మయపురాంతస్థాయ నమః. ఓం సూర్యమండలమధ్యగాయ నమః. ఓం కరాహతి విధ్వస్తసింధుసలిలాయ నమః. ఓం పూషదంతభిదే నమః. ఓం ఉమాంకకేళికుతికినే నమః. ఓం ముక్తిదాయ నమః. ఓం కులపాలనాయ నమః. ఓం కిరీటినే నమః. ఓం కుండలినే నమః. ఓం హారిణే నమః. ఓం వనమాలినే నమః. ఓం మనోమయాయ నమః. ఓం వైముఖ్యహతదైత్యశ్రియే నమః. ఓం పాదాహతిజితక్షితయే నమః. ఓం సద్యోజాతస్వర్ణముంజమేఖలినే నమః. ఓం దుర్నిమిత్తహృతే నమః. ఓం దుస్వప్నహృతే నమః. ఓం ప్రసహనాయ నమః. ఓం గుణినే నమః. ఓం నాదప్రతిష్ఠితాయ నమః. ఓం సురూపాయ నమః. ఓం సర్వనేత్రాధివాసాయ నమః. ఓం వీరాసన ఆశ్రయాయ నమః. ఓం పీతాంబరాయ నమః. ఓం కండరదాయ నమః. ఓం కండేందుకృతశేఖరాయ నమః. ఓం చిత్రాంకశ్యామదసనాయ నమః. ॐ फालचन्द्राय नमः। ॐ चतुर्भुजाय नमः। ॐ योगाधिपाय नमः। ॐ तारकस्थाय नमः। ॐ पुरुषाय नमः। ॐ गजकर्णाय नमः। ॐ गणाधिराजाय नमः। ॐ विजयस्थिराय नमः। ॐ गजपतिर्ध्वजिने नमः। ॐ देवदेवाय नमः। ॐ स्मरप्राणदीपकाय नमः। ॐ वायुकीलकाय नमः। ॐ विपश्चिद्वरदाय नमः। ॐ नादोन्नादभिन्नबलाहकाय नमः। ॐ वराहरदनाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ व्याघ्राजिनम्बराय नमः। ॐ इच्छाशक्तिधराय नमः। ॐ देवत्रात्रे नमः। ॐ दैत्यविमर्दनाय नमः। ॐ शम्भुवक्त्रोद्भवाय नमः। ॐ शम्भुकोपग्ने नमः। ॐ शम्भुहास्यभुवे नमः। ॐ शम्भुतेजसे नमः। ॐ शिवाशोकहारिणे नमः। ॐ गौरीसुखावहाय नमः। ॐ उमाङ्गमलजाय नमः। ॐ गौरीतेजोभुवे नमः। ॐ स्वर्धुनीभवाय नमः। ॐ यज्ञकायाय नमः। ॐ महानादाय नमः। ॐ गिरिवर्षमणे नमः। ॐ सुभाननाय नमः। ॐ सर्वात्मने नमः। ॐ सर्वदेवात्मने नमः। ॐ ब्रह्ममूर्ध्ने नमः। ॐ कपुप्सृतये नमः। ॐ ब्रह्माण्डकुम्भाय नमः। ॐ चिद्व्योमभालाय नमः। ॐ सत्यशिरोरुहाय नमः। ॐ जगज्जन्मलयोन्मेषनिमेषाय नमः। ॐ अग्नक्कसोमदृशे नमः। ॐ गिरीन्द्रैकरदाय नमः। ॐ धर्माधर्मोष्टाय नमः। ॐ सामबृंहिताय नमः। ॐ ग्रहक्षदसनाय नमः। ॐ वाणीजिह्वाय नमः। ॐ वासवनासिकाय नमः। ॐ कुलाचलांसाय नमः। ॐ सोमार्कघण्टाय नमः। ॐ रुद्रशिरोधराय नमः। ॐ नदीनदभुजाय नमः। ॐ सर्पाङ्गुलीकाय नमः। ॐ तारकानखाय नमः। ॐ भूमध्यसंस्थितकराय नमः। ॐ ब्रह्मविद्यामदोत्कटाय नमः। ॐ व्योमनाभये नमः। ॐ श्रीहृदयाय नमः। ॐ मेरुपृष्ठाय नमः। ॐ अर्णवोदराय नमः। ॐ कुक्षिस्थयक्षगन्धर्वरक्षकिन्नरमानुषाय नमः। ॐ पृथ्वीकटये नमः। ॐ सृष्टिलिङ्गाय नमः। ॐ शैलोरवे नमः। ॐ दस्रजानुकाय नमः। ॐ पातालजङ्घाय नमः। ॐ मुनिपदे नमः। ॐ कालाङ्गुष्ठाय नमः। ॐ त्रयीतनवे नमः। ॐ ज्योतिर्मण्डललाङ्गूलाय नमः। ॐ हृदयालाननिश्चलाय नमः। ॐ हृत्पद्मकर्णिकाशालिवियत्केलिसरोवराय नमः। ॐ सद्भक्तध्याननिगडाय नमः। ॐ पूजावारिनिवारिताय नमः। ॐ प्रतापिने नमः। ॐ कश्यपसुताय नमः। ॐ गणपाय नमः। ॐ विष्टपिने नमः। ॐ बलिने नमः। ॐ यशस्विने नमः। ॐ धार्मिकाय नमः। ॐ स्वोजसे नमः। ॐ प्रथमाय नमः। ॐ प्रथमेश्वराय नमः। ॐ चिन्तामणिद्वीपपतये नमः। ॐ कल्पद्रुमवनाललाय नमः। ॐ रत्नमण्डपमध्यस्थाय नमः। ॐ रत्नसिंहासनाश्रयाय नमः। ॐ तीव्राशिरोद्धृतपदाय नमः। ॐ ज्वालिनीमौलिललिताय नमः। ॐ नन्दानन्दितपीठश्रिये नमः। ॐ भोगदाभूषित आसनाय नमः। ॐ सकामदायिनीपीठाय नमः। ॐ स्फुरदृग्रासनाश्रयाय नमः। ॐ तेजोवती शिरोरत्नाय नमः। ॐ सच्चानिच्चावतंसिताय नमः। ॐ सविघ्ननाशिनीपीठाय नमः। ॐ सर्वशक्ति अम्बुजाश्रयाय नमः। ॐ लिपिपद्मासनाधाराय नमः। ॐ वह्निधामत्रयाश्रयाय नमः। ॐ उन्नतप्रपदाय नमः। ॐ गूढगुल्फाय नमः। ॐ संवृत्पाष्टिकाय नमः। ॐ पीनजङ्घाय नमः। ॐ श्लिष्टजानवे नमः। ॐ स्थूलोरवे नमः। ॐ प्रोन्नमत्कटये नमः। ॐ निम्ननाभये नमः। ॐ स्थूलकुक्षये नमः। ॐ पीनवक्षसे नमः। ॐ बृहद्भुजाय नमः। ॐ पीनस्कन्धाय नमः। ॐ कण्बुकण्ठाय नमः। ॐ लम्बोष्ठाय नमः। ॐ लम्बनासिकाय नमः। ॐ भग्नवामरदाय नमः। ॐ तुङ्गसव्यदन्ताय नमः। ॐ महाहनवे नमः। ॐ ह्रस्वनेत्रत्रयाय नमः। ॐ शूर्पकर्णाय नमः। ॐ निबिडमस्तकाय नमः। ॐ स्तबकाकारकुम्भाग्राय नमः। ॐ रत्नमौलये नमः। ॐ निरङ्कुशाय नमः। ॐ सर्पहारकटिसूत्राय नमः। ॐ सर्पयज्ञोपवीतये नमः। ॐ सर्पकोटीरकटकाय नमः। ॐ सर्पग्रैवेयकाङ्गदाय नमः। ॐ सर्पकक्षोदराबन्धाय नमः। ॐ सर्पराजोत्तरीयकाय नमः। ॐ रक्ताय नमः। ॐ रक्ताम्बरधराय नमः। ॐ रक्तमाल्यविभूषणाय नमः। ॐ रक्तेक्षणाय नमः। ॐ रक्तकराय नमः। ॐ रक्तताल्वोष्टपल्लवाय नमः। ॐ श्वेताय नमः। ॐ श्वेताम्बरधराय नमः। ॐ श्वेतमाल्यविभूषणाय नमः। ॐ श्वेतातपत्ररुचिराय नमः। ॐ श्वेतचामरवीजिताय नमः। ॐ सर्वावयवसम्पूर्णसर्वलक्षणलक्षिताय नमः। ॐ सर्वाभरणशोभाढ्याय नमः। ॐ सर्वशोभासमन्विताय नमः। ॐ सर्वमङ्गलमाङ्गल्याय नमः। ॐ सर्वकारणकारणाय नमः। ॐ सर्वदैककराय नमः। ॐ सार्गिणे नमः। ॐ बीजापूरिणे नमः। ॐ गदाधराय नमः। ॐ इक्षुचापधराय नमः। ॐ शूलिने नमः। ॐ चक्रपाणये नमः। ॐ सरोजभृते नमः। ॐ पासिने नमः। ॐ धृतोत्पलाय नमः। ॐ शालीमञ्जरीभृते नमः। ॐ स्वदन्तभृते नमः। ॐ कल्पवल्लीधराय नमः। ॐ विश्वाभयदैककराय नमः। ॐ वसिने नमः। ॐ अक्षमालाधराय नमः। ॐ ज्ञानमुद्रावते नमः। ॐ मुद्गरायुधाय नमः। ॐ पूर्णपात्रिणे नमः। ॐ कम्बुधराय नमः। ॐ विद्रुतालिसमुद्गकाय नमः। ॐ मातुलिङ्गधराय नमः। ॐ चूतकलिकाभृते नमः। ॐ कुटारवते नमः। ॐ पुष्करस्थस्वर्णघटीपूर्णरत्नाभिवर्षकाय नमः। ॐ भारतीसुन्दरीनाथाय नमः। ॐ विनायकरतिप्रियाय नमः। ॐ महालक्ष्मीप्रियतमाय नमः। ॐ सिद्धलक्ष्मीमनोरमाय नमः। ॐ रमारमेशपूर्वाङ्गाय नमः। ॐ दक्षिणोमामहेश्वराय नमः। ॐ महीवराहवामाङ्गाय नमः। ॐ रविकन्दर्पपश्चिमाय नमः। ॐ आमोदप्रमोदजननाय नमः। ॐ सप्रमोदप्रमोदनाय नमः। ॐ समेधितसमृद्धिश्रिये नमः। ॐ बुद्धिसिद्धिप्रवर्तकाय नमः। ॐ दत्तसौख्यसुमुखाय नमः। ॐ कान्तिकन्दलिताश्रयाय नमः। ॐ मदनावत्याश्रिताङ्घ्रये नमः। ॐ कृत्तदौर्मुख्यदुर्मुखाय नमः। ॐ विघ्नपल्लवोपघ्नाय नमः। ॐ सेवोन्निद्रमदद्रवाय नमः। ॐ विघ्नकृन्निघ्नचरणाय नमः। ॐ द्राविणीशक्तिसत्कृताय नमः। ॐ तीव्राप्रसन्ननयनाय नमः। ॐ ज्वालिनीपालतैकधृसे नमः। ॐ मोहिनीमोहनाय नमः। ॐ भोगदायिनी कान्तिमण्डिताय नमः। ॐ कामिनीकान्तवक्त्रश्रिये नमः। ॐ अधिष्ठितवसुन्धराय नमः। ॐ वसुन्धरा मदोन्मत्तमहाशङ्खनिधिप्रभवे नमः। ॐ नवद्वसुमती मौली महापद्मनिधिप्रभवे नमः। ॐ सर्वसद्गुरुसंसेव्याय नमः। ॐ शोचिष्केशहृदाश्रयाय नमः। ॐ ईशानमूर्ध्ने नमः। ॐ देवेन्द्रशिखायै नमः। ॐ पवननन्दनाय नमः। ॐ अग्रप्रत्यग्रनयनाय नमः। ॐ दिव्यास्त्राणां प्रयोगविदे नमः। ॐ ऐरावतादिसर्वासावारणावरणप्रियाय नमः। ॐ वज्राध्यस्त्रपरिवाराय नमः। ॐ गणचण्डसमाश्रयाय नमः। ॐ जया जया परिवाराय नमः। ॐ विजया विजयावहाय नमः। ॐ अजितार्चितपादाब्जाय नमः। ॐ नित्या नित्यावतंसिताय नमः। ॐ विलासिनीकृतोल्लासाय नमः। ॐ सौण्डी सौन्दर्यमण्डिताय नमः। ॐ अनन्तानन्तसुखदाय नमः। ॐ सुमङ्गलसुमङ्गलाय नमः। ॐ इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिनिषेविताय नमः। ॐ सुभगा संश्रितपदाय नमः। ॐ ललिता ललिताश्रयाय नमः। ॐ कामिनी कामनाय नमः। ॐ काममालिनी केलीललिताय नमः। ॐ सरस्वत्याश्रयाय नमः। ॐ गौरीनन्दनाय नमः। ॐ श्रीनिकेतनाय नमः। ॐ गुरुगुप्तपदाय नमः। ॐ वाचासिद्धाय नमः। ॐ वागीश्वरीपतये नमः। ॐ नलिनीकामुकाय नमः। ॐ वामारामाय नमः। ॐ ज्येष्ठामनोरमाय नमः। ॐ रौद्रीमुद्रितपादाब्जाय नमः। ॐ हुं बीजाय नमः। ॐ तुङ्गशक्तिकाय नमः। ॐ विश्वादिजननत्राणाय नमः। ॐ स्वाहाशक्तये नमः। ॐ सकीलकाय नमः। ॐ अमृताब्धिकृतावासाय नमः। ॐ मदघूर्णितलोचनाय नमः। ॐ उच्छिष्टगणाय नमः। ॐ उच्छिष्टगणेशाय नमः। ॐ गणनायकाय नमः। ॐ सर्वकालिकसंसिद्धये नमः। ॐ नित्यशैवाय नमः। ॐ दिगम्बराय नमः। ॐ अनपाय नमः। ॐ अनन्तदृष्टये नमः। ॐ अप्रमेयाय नमः। ॐ अजरामराय नमः। ॐ अनाविलाय नमः। ॐ अप्रतिरथाय नमः। ॐ अच्युताय नमः। ॐ अमृताय नमः। ॐ अक्षराय नमः। ॐ अप्रतर्क्याय नमः। ॐ अक्षयाय नमः। ॐ अजय्याय नमः। ॐ अनाधाराय नमः। ॐ अनामयाय नमः। ॐ अमलाय नमः। ॐ अमोघसिद्धये नमः। ॐ अद्वैताय नमः। ॐ अघोराय नमः। ॐ अप्रमिताननाय नमः। ॐ अनाकाराय नमः। ॐ अब्धिभूम्याग्निबलग्नाय नमः। ॐ अव्यक्तलक्षणाय नमः। ॐ आधारपीठाय नमः। ॐ आधाराय नमः। ॐ आधाराधेयवर्जिताय नमः। ॐ आखुखेतनाय नमः। ॐ आशापूरकाय नमः। ॐ आखुमहारदाय नमः। ॐ इक्षुसागरमध्यस्थाय नमः। ॐ इक्षुभक्षणलालसाय नमः। ॐ इक्षुचापातिरेकश्रिये नमः। ॐ इक्षुचापनिषेविताय नमः। ॐ इन्द्रगोपसमानश्रिये नमः। ॐ इन्द्रनीलसमुद्यतये नमः। ॐ इन्दीवरदलश्यामाय नमः। ॐ इन्दुमण्डलनिर्मलाय नमः। ॐ इष्मप्रियाय नमः। ॐ इडाभागाय नमः। ॐ इराधाम्ने नमः। ॐ इन्दिराप्रियाय नमः। ॐ इक्ष्वाकुविघ्नविध्वंसिने नमः। ॐ इति कर्तव्यतेप्सिताय नमः। ॐ ईशानमौलये नमः। ॐ ईशानाय नमः। ॐ ईशानसुताय नमः। ॐ ईतिघ्ने नमः। ॐ ईशनात्रयकल्पान्ताय नमः। ॐ ईहामात्रविवर्जिताय नमः। ॐ उपेन्द्राय नमः। ॐ उडुभृण्मोल्लये नमः। ॐ उण्डेरकबलिप्रियाय नमः। ॐ उन्नताननाय नमः। ॐ उत्तुङ्गाय नमः। ॐ उदारत्रिदशाग्रण्ये नमः। ॐ ऊर्जस्वते नमः। ॐ उष्मलमदाय नमः। ॐ ऊहापोहदुरासदाय नमः। ॐ ऋग्यजुस्सामसम्भूतये नमः। ॐ वृद्धिसिद्धिप्रवर्तकाय नमः। ॐ ऋजुचित्तैकसुलभाय नमः। ॐ ऋणत्रयमोचकाय नमः। ॐ स्वभक्तानां लुप्तविघ्नाय नमः। ॐ सुरद्विषां लुप्तशक्तये नमः। ॐ विमुखार्चानां लुप्तश्रिये नमः। ॐ लूताविस्फोटनाशनाय नमः। ॐ एकारपीठमध्यस्थाय नमः। ॐ एकपादकृतासनाय नमः। ॐ एजिताखिलदैत्यश्रिये नमः। ॐ एधिताखिलसंश्रयाय नमः। ॐ ऐश्वर्यनिधये नमः। ॐ ऐश्वर्याय नमः। ॐ ऐहिकामुष्मिकप्रदाय नमः। ॐ ऐरम्मदसमोन्मेषाय नमः। ॐ ऐरावतनिभाननाय नमः। ॐ ओंकारवाच्याय नमः। ॐ ओंकाराय नमः। ॐ ओजस्वते नमः। ॐ ओषधीपतये नमः। ॐ औदार्यनिधये नमः। ॐ औद्धत्यधुर्याय नमः। ॐ औन्नत्यनिस्वनाय नमः। ॐ सुरनागानामङ्कुशाय नमः। ॐ सुरविद्विषामङ्कुशाय नमः। ॐ अहः समस्तविसर्गान्तपदेषु परिकीर्तिताय नमः। ॐ कमण्डलुधराय नमः। ॐ कल्पाय नमः। ॐ कपर्धिने नमः। ॐ कलभाननाय नमः। ॐ कर्मसाक्षिणे नमः। ॐ कर्मकर्त्रे नमः। ॐ कर्माकर्मफलप्रदाय नमः। ॐ कदम्बगोलकाकाराय नमः। ॐ कूष्माण्डगणनायकाय नमः। ॐ कारुण्यदेहाय नमः। ॐ कपिलाय नमः। ॐ कथकाय नमः। ॐ कटिसूत्रभृते नमः। ॐ खर्वाय नमः। ॐ खड्गप्रियाय नमः। ॐ खड्गकान्तान्तस्ताय नमः। ॐ खनिर्मलाय नमः। ॐ खल्वाटशृङ्गनिलयाय नमः। ॐ खट्वाङ्गिने नमः। ॐ खदुरासदाय नमः। ॐ गुणाढ्याय नमः। ॐ गहनाय नमः। ॐ गस्थाय नमः। ॐ गद्यपद्यसुधार्णवाय नमः। ॐ गद्यगानप्रियाय नमः। ॐ गर्जाय नमः। ॐ गीतगीर्वाणपूर्वजाय नमः। ॐ गुह्याचाररताय नमः। ॐ गुह्याय नमः। ॐ गुह्यागमनिरूपिताय नमः। ॐ गुहाशयाय नमः। ॐ गुहाब्धिस्थाय नमः। ॐ गुरुगम्याय नमः। ॐ गुरोर्गुरवे नमः। ॐ घण्टाघर्घरिकामालिने नमः। ॐ घटकुम्भाय नमः। ॐ घटोदराय नमः। ॐ चण्डाय नमः। ॐ चण्डेश्वरसुहृदे नमः। ॐ चण्डीसाय नमः। ॐ चण्डविक्रमाय नमः। ॐ चराचरपतये नमः। ॐ चिन्तामणिचर्वणलालसाय नमः। ॐ छन्दसे नमः। ॐ छन्दोवपुषे नमः। ॐ छन्दोदुर्लक्षाय नमः। ॐ छन्दविग्रहाय नमः। ॐ जगद्योनये नमः। ॐ जगत्साक्षिणे नमः। ॐ जगदीशाय नमः। ॐ जगन्मयाय नमः। ॐ जपाय नमः। ॐ जपपराय नमः। ॐ जप्याय नमः। ॐ जिह्वासिंहासनप्रभवे नमः। ॐ झलज्गलोल्लसद्दानझुङ्कारि भ्रमराकुलाय नमः। ॐ टङ्कारस्फारसंरावाय नमः। ॐ टङ्कारिमणिरूपुराय नमः। ॐ ठद्वयी पल्लवान्तस्थसर्वमन्त्रैकसिद्धिदाय नमः। ॐ डिण्डिमुण्डाय नमः। ॐ डाकिनीसाय नमः। ॐ डामराय नमः। ॐ डिण्डिमप्रियाय नमः। ॐ ढक्कानिनादमुदिताय नमः। ॐ ढौकाय नमः। ॐ ढुण्डिविनायकाय नमः। ॐ तत्त्वानां परमाय तत्त्वाय नमः। ॐ तत्त्वं पदनिरूपिताय नमः। ॐ तारकान्तरसंस्थानाय नमः। ॐ तारकाय नमः। ॐ तारकान्तकाय नमः। ॐ स्थाणवे नमः। ॐ स्थाणुप्रियाय नमः। ॐ स्थात्रे नमः। ॐ स्थावराय जङ्गमाय जगते नमः। ॐ दक्षयज्ञप्रमथनाय नमः। ॐ दात्रे नमः। ॐ दानवमोहनाय नमः। ॐ दयावते नमः। ॐ दिव्यविभवाय नमः। ॐ दण्डभृते नमः। ॐ दण्डनायकाय नमः। ॐ दन्तप्रभिन्नाभ्रमालाय नमः। ॐ दैत्यवारणदारणाय नमः। ॐ द्रंश्रालग्नद्विपघटाय नमः। ॐ देवार्धनृगजाकृतये नमः। ॐ धनधान्यपतये नमः। ॐ धन्याय नमः। ॐ धनदाय नमः। ॐ धरणीधराय नमः। ॐ ध्यानैकप्रकटाय नमः। ॐ ध्येयाय नमः। ॐ ध्यानाय नमः। ॐ ध्यानपरायणाय नमः। ॐ नन्द्याय नमः। ॐ नन्दिप्रियाय नमः। ॐ नादाय नमः। ॐ नादमध्यप्रतिष्ठिताय नमः। ॐ निष्कलाय नमः। ॐ निर्मलाय नमः। ॐ नित्याय नमः। ॐ नित्यानित्याय नमः। ॐ निरामयाय नमः। ॐ परस्मै व्योम्ने नमः। ॐ परस्मै धाम्ने नमः। ॐ परमात्मने नमः। ॐ परस्मै पदाय नमः। ॐ परात्पराय नमः। ॐ पशुपतये नमः। ॐ पशुपाशविमोचकाय नमः। ॐ पूर्णानन्दाय नमः। ॐ परानन्दाय नमः। ॐ पुराणपुरुषोत्तमाय नमः। ॐ पद्मप्रसन्ननयनाय नमः। ॐ प्रणताज्ञानमोचकाय नमः। ॐ प्रमाणप्रत्ययातीताय नमः। ॐ प्रणतार्तिनिवारणाय नमः। ॐ फलहस्ताय नमः। ॐ फणिपतये नमः। ॐ फेत्काराय नमः। ॐ फणितप्रियाय नमः। ॐ बाणार्चिताङ्घ्रियुगलाय नमः। ॐ बालकेलिकुतूहलिने नमः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मार्चितपदाय नमः। ॐ ब्रह्मचारिणे नमः। ॐ बृहस्पतये नमः। ॐ बृहत्तमाय नमः। ॐ ब्रह्मपराय नमः। ॐ ब्रह्मण्याय नमः। ॐ ब्रह्मवित्प्रियाय नमः। ॐ बृहन्नादाग्रचीत्काराय नमः। ॐ ब्रह्माण्डावलिमेखलाय नमः। ॐ भ्रूक्षेपदत्तलक्ष्मीकाय नमः। ॐ भर्गाय नमः। ॐ भद्राय नमः। ॐ भयापहाय नमः। ॐ भगवते नमः। ॐ भक्तिसुलभाय नमः। ॐ भूतिदाय नमः। ॐ भूतिभूषणाय नमः। ॐ भव्याय नमः। ॐ भूतालयाय नमः। ॐ भोगदात्रे नमः। ॐ भ्रूमध्यगोचराय नमः। ॐ मन्त्राय नमः। ॐ मन्त्रपतये नमः। ॐ मन्त्रिणे नमः। ॐ मदमत्तमनोरमाय नमः। ॐ मेखलावते नमः। ॐ मन्दगतये नमः। ॐ मतिमत्कमलेक्षणाय नमः। ॐ महाबलाय नमः। ॐ महावीर्याय नमः। ॐ महाप्राणाय नमः। ॐ महामनसे नमः। ॐ यज्ञाय नमः। ॐ यज्ञपतये नमः। ॐ यज्ञगोप्ते नमः। ॐ यज्ञफलप्रदाय नमः। ॐ यशस्कराय नमः। ॐ योगगम्याय नमः। ॐ याज्ञिकाय नमः। ॐ याजकप्रियाय नमः। ॐ रसाय नमः। ॐ रसप्रियाय नमः। ॐ रस्याय नमः। ॐ रञ्जकाय नमः। ॐ रावणार्चिताय नमः। ॐ रक्षोरक्षाकराय नमः। ॐ रत्नगर्भाय नमः। ॐ राज्यसुखप्रदाय नमः। ॐ लक्षाय नमः। ॐ लक्षालक्ष्यप्रदाय नमः। ॐ लयस्थाय नमः। ॐ लड्डुकप्रियाय नमः। ॐ लानप्रियाय नमः। ॐ लास्यपराय नमः। ॐ लाभकृल्लोकविसृताय नमः। ॐ वरेण्याय नमः। ॐ वरेण्याय नमः। ॐ वह्निवदनाय नमः। ॐ वन्द्याय नमः। ॐ वेदान्तगोचराय नमः। ॐ विकत्रे नमः। ॐ विश्वतश्चक्षुषे नमः। ॐ विधात्रे नमः। ॐ विश्वतोमुखाय नमः। ॐ वामदेवाय नमः। ॐ विश्वनेते नमः। ॐ विज्रिवज्रनिवारणाय नमः। ॐ विश्वबन्धनविष्कम्भाधाराय नमः। ॐ विश्वेश्वरप्रभवे नमः। ॐ शब्दब्रह्मणे नमः। ॐ समप्राप्याय नमः। ॐ शम्भुशक्तिगणेश्वराय नमः। ॐ शास्त्रे नमः। ॐ शिखाग्रनिलयाय नमः। ॐ शरण्याय नमः। ॐ शिखिरीश्वराय नमः। ॐ षड्ऋतुकुसुमस्रग्विणे नमः। ॐ षडाधाराय नमः। ॐ षडक्षराय नमः। ॐ संसारवैद्याय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वभेषजभेषजाय नमः। ॐ सृष्टिस्थितिलयक्रीडाय नमः। ॐ सुरकुञ्जरभेदनाय नमः। ॐ सिन्दूरितमहाकुम्भाय नमः। ॐ सद्सद्व्यक्तिदायकाय नमः। ॐ साक्षिणे नमः। ॐ समुद्रमथनाय नमः। ॐ स्वसंवेद्याय नमः। ॐ स्वदक्षिणाय नमः। ॐ स्वतन्त्राय नमः। ॐ सत्यसङ्कल्पाय नमः। ॐ सामगानरताय नमः। ॐ सुखिने नमः। ॐ हंसाय नमः। ॐ हस्तिपिशाचीसाय नमः। ॐ हवनाय नमः। ॐ हव्यकव्यभुजे नमः। ॐ हव्याय नमः। ॐ हुतप्रियाय नमः। ॐ हर्षाय नमः। ॐ हुल्लेकामन्त्रमध्यगाय नमः। ॐ क्षेत्राधिपाय नमः। ॐ क्षमाभर्त्रे नमः। ॐ क्षमापरपरायणाय नमः। ॐ क्षिप्रक्षेमकराय नमः। ॐ क्षेमानन्दाय नमः। ॐ क्षोणीसुरद्रुमाय नमः। ॐ धर्मप्रदाय नमः। ॐ अर्धदाय नमः। ॐ कामदात्रे नमः। ॐ सौभाग्यवर्धनाय नमः। ॐ विद्याप्रदाय नमः। ॐ विभवदाय नमः। ॐ भुक्तिमुक्तिफलप्रदाय नमः। ॐ अभिरूप्यकराय नमः। ॐ वीरश्रीप्रदाय नमः। ॐ विजयप्रदाय नमः। ॐ सर्ववस्यकराय नमः। ॐ गर्भदोषघ्ने नमः। ॐ पुत्रपौत्रदाय नमः। ॐ मेधादाय नमः। ॐ कीर्तिदाय नमः। ॐ शोकहारिणे नमः। ॐ दौर्भाग्यनाशनाय नमः। ॐ प्रतिवादिमुखस्तम्भाय नमः। ॐ रुष्टचित्तप्रसादनाय नमः। ॐ पराभिचारशमनाय नमः। ॐ दुःखभञ्जनकारकाय नमः। ॐ लवाय नमः। ॐ त्रुटये नमः। ॐ कलायै नमः। ॐ काष्ठायै नमः। ॐ निमेषाय नमः। ॐ तत्पराय नमः। ॐ क्षणाय नमः। ॐ घट्यै नमः। ॐ मुहूर्ताय नमः। ॐ प्रहराय नमः। ॐ दिवा नमः। ॐ नक्तं नमः। ॐ अहर्निशं नमः। ॐ पक्षाय नमः। ॐ मासाय नमः। ॐ अयनाय नमः। ॐ वर्षाय नमः। ॐ युगाय नमः। ॐ कल्पाय नमः। ॐ महालयाय नमः। ॐ रासये नमः। ॐ तारायै नमः। ॐ तिथये नमः। ॐ योगाय नमः। ॐ वाराय नमः। ॐ करणाय नमः। ॐ अंसकाय नमः। ॐ लग्नाय नमः। ॐ होरायै नमः। ॐ कालचक्राय नमः। ॐ मेरवे नमः। ॐ सप्तर्षिभ्यो नमः। ॐ ध्रुवाय नमः। ॐ राहवे नमः। ॐ मन्दाय नमः। ॐ कवये नमः। ॐ जीवाय नमः। ॐ बुधाय नमः। ॐ भौमाय नमः। ॐ शशिने नमः। ॐ रवये नमः। ॐ कालाय नमः। ॐ सृष्टये नमः। ॐ स्थितये नमः। ॐ विश्वस्मै स्थावराय जङ्गमाय नमः। ॐ भुवे नमः। ॐ अद्भ्यो नमः। ॐ अग्नये नमः। ॐ मरुते नमः। ॐ व्योमने नमः। ॐ अहङ्कृतये नमः। ॐ प्रकृतये नमः। ॐ पुंसे नमः। ॐ ब्रह्मणे नमः। ॐ विष्णवे नमः। ॐ शिवाय नमः। ॐ रुद्राय नमः। ॐ ईशाय नमः। ॐ शक्तये नमः। ॐ सदाशिवाय नमः। ॐ त्रिदशेभ्यो नमः। ॐ पितृभ्यो नमः। ॐ सिद्धेभ्यो नमः। ॐ यक्षेभ्यो नमः। ॐ रक्षोभ्यो नमः। ॐ किन्नरेभ्यो नमः। ॐ साध्येभ्यो नमः। ॐ विद्याधरेभ्यो नमः। ॐ भूतेभ्यो नमः। ॐ मनुष्येभ्यो नमः। ॐ पशुभ्यो नमः। ॐ खगेभ्यो नमः। ॐ समुद्रेभ्यो नमः। ॐ सरिद्भ्यो नमः। ॐ शैलेभ्यो नमः। ॐ भूताय नमः। ॐ भव्याय नमः। ॐ भवोद्भवाय नमः। ॐ साङ्ख्याय नमः। ॐ पातञ्जलाय नमः। ॐ योगाय नमः। ॐ पुराणेभ्यो नमः। ॐ श्रुत्यै नमः। ॐ स्मृत्यै नमः। ॐ वेदाङ्गेभ्यो नमः। ॐ सदाचाराय नमः। ॐ मीमांसायै नमः। ॐ न्यायविस्तराय नमः। ॐ आयुर्वेदाय नमः। ॐ धनुर्वेदीय नमः। ॐ गान्धर्वाय नमः। ॐ काव्यनाटकाय नमः। ॐ वैखानसाय नमः। ॐ भागवताय नमः। ॐ सात्वताय नमः। ॐ पाञ्चरात्रकाय नमः। ॐ शैवाय नमः। ॐ पाशुपताय नमः। ॐ कालामुखाय नमः। ॐ भैरवशासनाय नमः। ॐ शाक्ताय नमः। ॐ वैनायकाय नमः। ॐ सौराय नमः। ॐ जैनाय नमः। ॐ आर्हतसहितायै नमः। ॐ सते नमः। ॐ असते नमः। ॐ व्यक्ताय नमः। ॐ अव्यक्ताय नमः। ॐ सचेतनाय नमः। ॐ अचेतनाय नमः। ॐ बन्धाय नमः। ॐ मोक्षाय नमः। ॐ सुखाय नमः। ॐ भोगाय नमः। ॐ अयोगाय नमः। ॐ सत्याय नमः। ॐ अणवे नमः। ॐ महते नमः। ॐ स्वस्ति नमः। ॐ हुं नमः। ॐ फट् नमः। ॐ स्वधा नमः। ॐ स्वाहा नमः। ॐ श्रौषण्णम नमः। ॐ वौषण्णम नमः। ॐ वषण्णम नमः। ॐ नमो नमः। ॐ ज्ञानाय नमः। ॐ विज्ञानाय नमः। ॐ आनन्दाय नमः। ॐ बोधाय नमः। ॐ संविदये नमः। ॐ समाय नमः। ॐ यमाय नमः। ॐ एकस्मै नमः। ॐ एकाकराधराय नमः। ॐ एकाक्षरपरायणाय नमः। ॐ एकाग्रधिये नमः। ॐ एकवीराय नमः। ॐ एकानेकस्वरूपधृत् नमः। ॐ द्विरूपाय नमः। ॐ द्विभुजाय नमः। ॐ द्वक्षाय नमः। ॐ द्विरदाय नमः। ॐ द्विपरक्षकाय नमः। ॐ द्वैमातुराय नमः। ॐ द्विवदनाय नमः। ॐ द्वन्द्वातीताय नमः। ॐ द्वातीगाय नमः। ॐ त्रिधाम्ने नमः। ॐ त्रिकराय नमः। ॐ त्रेतात्रिवर्गफलदायकाय नमः। ॐ त्रिगुणात्मने नमः। ॐ त्रिलोकादये नमः। ॐ त्रिशक्तिकाय नमः। ॐ त्रिलोचनाय नमः। ॐ चतुर्बाहवे नमः। ॐ चतुर्दन्ताय नमः। ॐ चतुरात्मने नमः। ॐ चतुर्मुखाय नमः। ॐ चतुर्विधोपायमयाय नमः। ॐ चतुर्वर्णाश्रम आश्रयाय नमः। ॐ चतुर्विधवचोवृत्तिपरिवृत्तिप्रवर्तकाय नमः। ॐ चतुर्धीपूजनप्रीताय नमः। ॐ चतुर्धीतिथिसम्भवाय नमः। ॐ पञ्चाक्षरात्मने नमः। ॐ पञ्चात्मने नमः। ॐ पञ्चास्याय नमः। ॐ पञ्चकृच्छकृते नमः। ॐ पञ्चाधाराय नमः। ॐ पञ्चवर्णाय नमः। ॐ पञ्चाक्षरपरायणाय नमः। ॐ पञ्चतालाय नमः। ॐ पञ्चकराय नमः। ॐ पञ्चप्रणवभाविताय नमः। ॐ पञ्चब्रह्ममयस्फूर्तये नमः। ॐ पञ्चावरणवारिताय नमः। ॐ पञ्चभक्षप्रियाय नमः। ॐ पञ्चबाणाय नमः। ॐ पञ्चशिवात्मकाय नमः। ॐ षट्कोणपीठाय नमः। ॐ षट्चक्रधाम्ने नमः। ॐ षड्ग्रन्थिभेदकाय नमः। ॐ षडध्वध्वान्तविध्वंसिने नमः। ॐ षडङ्गुलमहाह्रदाय नमः। ॐ षण्मुखाय नमः। ॐ षण्मुखभ्रात्रे नमः। ॐ षट्शक्तिपरिवारिताय नमः। ॐ षट्वैरिवर्गविध्वंसिने नमः। ॐ षट् ऊर्मीमयभञ्जनाय नमः। ॐ षट्तर्कदूराय नमः। ॐ षट्कर्मनिरताय नमः। ॐ षट्रसाश्रयाय नमः। ॐ सप्तपातालचरणाय नमः। ॐ सप्तद्वीपोरुमण्डलाय नमः। ॐ सप्तस्वर्लोकमुकुटाय नमः। ॐ सप्तसाप्तिवरप्रदाय नमः। ॐ सप्ताङ्गराज्यसुखदाय नमः। ॐ सप्तर्षिगणमण्डिताय नमः। ॐ सप्तछन्दोनिधये नमः। ॐ सप्तहोत्रे नमः। ॐ सप्तस्वर आश्रयाय नमः। ॐ सप्ताब्धिकेलिकासाराय नमः। ॐ सप्तमातृनिषेविताय नमः। ॐ सप्तछन्दोमोदमदाय नमः। ॐ सप्तछन्दोमखप्रभवे नमः। ॐ अष्टमूर्तिध्येयमूर्तये नमः। ॐ अष्टप्रकृतिकारणाय नमः। ॐ अष्टाङ्गयोगफलभुवे नमः। ॐ अष्टशक्तिसमृद्धश्रिये नमः। ॐ अष्ट ऐश्वर्यप्रदायकाय नमः। ॐ अष्टपीठोपपीठश्रिये नमः। ॐ अष्टमातृसमावृताय नमः। ॐ अष्टभैरवसेव्याय नमः। ॐ अष्टवसुवन्ध्याय नमः। ॐ अष्टमूर्तिभृते नमः। ॐ अष्टचक्रस्फुरन्मूर्तये नमः। ॐ अष्टद्रव्यहविप्रियाय नमः। ॐ नवनागासनाध्यासिने नमः। ॐ नवनिध्य अनुशासिताय नमः। ॐ नवद्वारपुराधाराय नमः। ॐ नवाधारनिकेतनाय नमः। ॐ नवनारायणस्तुत्याय नमः। ॐ नवदुर्गानिषेविताय नमः। ॐ नवनादमहानाथाय नमः। ॐ नवनागविभूषणाय नमः। ॐ नवरत्नविचित्राङ्गाय नमः। ॐ नवशक्तिशिरोद्धृताय नमः। ॐ दशात्मकाय नमः। ॐ दशभुजाय नमः। ॐ दशदिक्पतिवन्दिताय नमः। ॐ दशाध्यायाय नमः। ॐ दशप्राणाय नमः। ॐ दश इन्द्रियनियामकाय नमः। ॐ दशाक्षरमहामन्त्राय नमः। ॐ दासासाव्यापिविग्रहाय नमः। ॐ एकादशादिभिरुद्रैः स्तुताय नमः। ॐ एकादश अक्षराय नमः। ॐ द्वादश उद्दण्डदोर्दण्डाय नमः। ॐ द्वादशान्तनिकेतनाय नमः। ॐ त्रयोदशाभिधाभिन्नविश्वे देवादिदैवताय नमः। ॐ चतुर्दश इन्द्रवरदाय नमः। ॐ चतुर्दशमनुप्रभवे नमः। ॐ चतुर्दशादिविद्याढ्याय नमः। ॐ चतुर्दशजगत्प्रभवे नमः। ॐ सामपञ्चदशाय नमः। ॐ पञ्चदशी सीतांसुनिर्मलाय नमः। ॐ षोडशाधारनिलयाय नमः। ॐ षोडशस्वरमातृकाय नमः। ॐ षोडशान्तपदावासाय नमः। ॐ षोडशेन्दुकलात्मकाय नमः। ॐ कलायै सपदृश्यै नमः। ॐ सप्तदशाय नमः। ॐ सप्तदशाक्षराय नमः। ॐ अष्टादशद्वीपपतये नमः। ॐ अष्टादशपुराणकृते नमः। ॐ अष्टादश औषधीसृष्टये नमः। ॐ अष्टादशविधिस्मृताय नमः। ॐ अष्टादशलिपिव्यष्टिसमिष्टिज्ञानकोविदाय नमः। ॐ एकविंशाय पुंसे नमः। ॐ एकविंशत् अङ्गुलिपल्लवाय नमः। ॐ चतुर्विंशतितत्त्वात्मने नमः। ॐ पञ्चविंशाख्यपुरुषाय नमः। ॐ सप्तविंशतितारेशाय नमः। ॐ सप्तविंशतियोगकृते नमः। ॐ द्वात्रिंशत् भैरवाधीशाय नमः। ॐ चतुस्त्रिंशन्महाह्रदाय नमः। ॐ षट्त्रिंशत्तत्त्वसम्भूतये नमः। ॐ अष्टात्रिंशकलातनवे नमः। ॐ नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलाय नमः। ॐ पञ्चाशदक्षरी श्रेण्यै नमः। ॐ पञ्चाशद्रुद्रविग्रहाय नमः। ॐ पञ्चाशद्विष्णुशक्तीशाय नमः। ॐ पञ्चाशन्मातृकालयाय नमः। ॐ द्विपञ्चाशद्रपुः श्रेण्यै नमः। ॐ त्रिषष्टि अक्षरसंश्रयाय नमः। ॐ चतुष्षष्ट्वर्णनिर्नेत्रे नमः। ॐ चतुष्षष्टिकलानिधये नमः। ॐ चतुष्षष्टिमहासिद्धयोगिनी वृन्दवन्दिताय नमः। ॐ अष्टषष्टिमहातीर्थभैरवभावनाय नमः। ॐ चतुर्नवतिमन्त्रात्मने नमः। ॐ षण्णवत्यधिकप्रभवे नमः। ॐ शतानन्दाय नमः। ॐ शतधृतये नमः। ॐ शतपत्रायते क्षणाय नमः। ॐ शतानीकाय नमः। ॐ शतमखाय नमः। ॐ शतधारावरायुधाय नमः। ॐ सहस्रपत्रनिलयाय नमः। ॐ सहस्रफणिभूषणाय नमः। ॐ सहस्रशीर्षण्पुरुषाय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपदे नमः। ॐ सहस्रनामसंस्तुत्याय नमः। ॐ सहस्राक्षबलापहाय नमः। ॐ दशसहस्रफणभृत् फणिराजकृतासनाय नमः। ॐ 88,सहस्राध्यमहश्रीस्तोत्रयन्त्रिताय नमः। ॐ लक्षाधीशप्रियाधाराय नमः। ॐ लक्षाधारमनोमयाय नमः। ॐ चतुर्लक्षजपप्रीताय नमः। ॐ चतुर्लक्षप्रकाशिताय नमः। ॐ 84,लक्षाणां जीवानां देह संस्थिताय नमः। ॐ कोटिसूर्यप्रतीकासाय नमः। ॐ कोटिचन्द्रांशुनिर्मलाय नमः। ॐ शिवाभवाद्युष्टकोटिविनायक धुरन्धराय नमः। ॐ सप्तकोटिमहामन्त्रमन्त्रितावयव द्युतये नमः। ॐ 33 कोटिसुरश्रेणी प्रणतपादुकाय नमः। ॐ अनन्तनाम्ने नमः। ॐ अनन्तश्रिये नमः। ॐ अनन्तानन्तसौख्यदाय नमः। इति श्रीगणपतिसहस्रनामावलिः सम्पूर्णम्। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। शुभं भवतु। सर्वे जना सुखिनो भवन्तु।